नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शंकरात्मने यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मा त्वत्सवितु वरिण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुत्यं भावमुक्ति कोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितु वरिण्यं यन्मण्डलं ज्ञानगणं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितु वरिण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य बुद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मा तत्सवितु वरिण्यं यन्मण्डलं व्याधिविनाशदक्षं यदुर्गयजुः समासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मा तत्सवितु वरिण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गाः यद्योगितो योगजुषां च सङ्गाः पुनातु मां तत्सवितु वरिण्यं यन्मण्डलं सर्वजनेषु पूजितं ज्योतिश्च कुर्यादिह मर्त्यलोके यत्कालकल्पक्षयकारणं च पुनातु मा तत्सवितु वरिण्यं यन्मण्डलं विश्वसृजां प्रसिद्धमुत्पत्तिरक्षाप्रलय प्रगल्पं यस्मिन् जगत् संहरेत् किलं च पुनातु मा तत्सवितु वरिण्यं यन्मण्डलं सर्वगतस्य विष्णोरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितु वरेण्यं यन्मण्डलं वेदविधि वदन्ति गायन्ति यच्चारणसिद्धसङ्गाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितु वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेदं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं मण्डलात्मकमिदं पुण्यः य पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीमद आदित्यहृदये मण्डलात्मकं स्तोत्रं सम्पूर्णम्।